अवधूत चिंतन श्री गुरुदेव दत्त श्री दत्तस्तव स्तोत्र भूतप्रेत पिशाचाद्या यस्य स्मरण मात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितं
वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां
शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत्
भूतप्रेतपिशाचाद्य यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्य यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्य यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्य यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्य यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं
यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेद् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेद् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेद् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेद् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेद् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां
शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत्
भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं
यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेद् दत्तप्रियो भवेत्। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेद् दत्तप्रियो भवेत्। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेद् दत्तप्रियो भवेत्। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेद् दत्तप्रियो भवेत्। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेद् दत्तप्रियो भवेत्। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां
शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेद्दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेद्दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेद्दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेद्दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेद्दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं
संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते यैष सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते यैष सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते यैष सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते यैष सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामितं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामितम् वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामितं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते यैष सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयशः काम दातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत्
भूतप्रेतपिशाचाद्य यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्य यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्य यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्य यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्येमं पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्य यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नां स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नां शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नां क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं
वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं यन्नाम स्मरणात् दैन्यं पापं तापश्च नश्यति भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं दद्रुस्फोटककुष्ठादि महामारी विसूचिका नश्यन्ति अन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत् स्मरणतो दत्तात्रेयं नमामि तं सर्पवृश्चिकदष्टानां विशार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं यत् शिष्यस्मरणात् सद्यो गतनिष्टादि लभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं जयलाभयशः कामदातुर्दत्तस्य यास्तवं भोगमोक्षप्रदस्य मम पठेत् दत्तप्रियो भवेत् इति श्री वासुदेवानन्द सरस्वती विरचितं दत्तस्तव स्तोत्रं सम्पूर्णम् श्री दत्तात्रेयार्पणमस्तु हरि ओम।